आत्यौ चित्रौ जगतो निधानौ द्यावा भूमि चरथ सगुं सखायौ तावश्विना रासभा आश्वाहवं मे सुभस्पति आगतकुं सूर्यया सह युग्रोह भुज्युमश्विनोद मेघे तयन्न कश्चिन्ममृवाङ् अवाहाः तमोहधुर्नौभिरा आत्मन्वतेभिः अन्तरिक्षवृद्भिरपोदकाभिः तिस्रः क्षपस्त्रिरः तिव्रजद्भिः नासत्या भुज्युमोहतुः पतङ्गैः समुद्रस्य धन्वन्नार्द्रस्य पारे त्रिभिरधैः शतपद्भिः षडस्वैः सवितारं वितन्वन्तम् अनुबध्नाति शाम्बरः आपपूरुषं परश्चैव सवितारे पशो भवतु चिकुं सुतृप्तं विदित्वैव बहु सोमगिरं वशी अन्वेति दुग्रो वक्रियान्तम् आयसूयान् सोमतृप्सुषु ससङ्ग्रामस्तमो द्योत्योतः सूर्यादित्यों श्रीं सूर्यादित्यों ओं सं सोममण्डलाय कामपदषोडशकलात्मने हरिहर ब्रह्मात्मनि संज्ञाच्छाया समेत सवितृ सूर्यनारायणस्य परब्रह्मणः प्रधानपात्रामृताय नमः इति शुद्धोदकेन पूर्या महानाम्ने भरतककुं सग्स्पर्श महानाम्नेर्महामानाः महासोमः सस्वः देवीः पर्जन्यसुपरीः पुत्रवत्वाय मे सुता शिवानस्य ब्रह्मा मध्ये मातृगणाः स्मृताः कुक्षौटसागराः सर्वे सप्तद्वीपावसन्धरा ऋग्वेदोदयर्वेदः सामवेदोह्यथर्वणः अङ्गैः सहिताः सर्वे कलशां समाश्रिताः कलशे धावति पवित्रे प्रतिशिच्यते उत्सैर्यज्ञेषु वर्तते आपोवायतुं सर्वपुष्पाभूतान्यापः पुराणा वा आपपुष्पा पूर्णमापमृत्मापसम्राडापो विराडापस्वराडापश्चन्दागुष्यापो जीयते गुष्यापो युजो गुष्यापो सत्यमाप सर्वा देवतापो भूर्भुवस्वरापोवं गंगे जीवने कृष्णे गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु कावेरी तुङ्गभद्रा च कृष्णवेण्या च गोधुमे भागीरथीति विख्याताः पञ्चगङ्गा प्रकीर्तिताः ब्रह्माण्डोदरतीर्थानगरे स्पष्टानिर्वेतेन सत्येन मे देवातीर्थं देहि दिवाकरा ओं नमो भगवत्यम्बे अम्बिके अम्बालिके महाभगवान्यैक्ये भगवत्ये शेषतीर्थालवाले ह्रीं श्रीं शिवडादुडे विष्णुपादाक्रां सम्भूते गंगे गंगाम्बिके स्वाहा गंगामावाहयामि स्थापयामि पूजयामि तत्र स्वामस्य षोडशकलाय जयेत् ओं श्रीं सूर्यादित्यों ओं अम् अमृताकलाय नमः मानदाकलाय नमः इं पूषाकलाय नमः ईं तुष्टिकलाय नमः ॐ पुष्टिकलाय नमः ॐ ऋतिकलाय नमः ॐ धृतिकलाय नमः ॐ शिशनीकलाय नमः ॐ चन्द्रिकाकलाय नमः कान्तिकलाय नमः ॐ ईं ज्योत्सनाकलाय नमः ॐ श्रीकलाय नमः ॐ प्रीतिकलाय नमः ॐ मंगताकलाय नमः अं पूर्णाकलाय नमः अह पूर्णामृताकलाय नमः माप्याय स्वस्मै तुते विश्वतः समृष्टियं भवावादस्य संगधेवमसनीते पुनरस्मात् शिक्षुप्न प्राणमहनो धे भगं योगपश्येम सूर्यमचरन्तं नमते मलया आनस्वस्ति अमृतमयि प्राणामृतमं प्राणानां विद्धास्थानमुपैते प्राणवायु इन्द्रवायु प्राणो नवमः हस्तस्मा अन्वमेहन इन्द्रवायु उक्तं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमेव बन्धनान् मृत्योर्मुक्षीमामृता आदित्यभमन्त्र्या फटित्यस्त्रेण गालिनीं प्रदर्श्य क्षिमित गरुडमुद्रया निर्विषीकृत्यामते धेनुमुद्रया मृतीकृत्या यन्त्रं पूर्ववदा विलिख्य तत्र बिन्दुत्रिकोणवृत्तं च षट्कोणं वृत्तयुग्मकं वसुकोणं तथा वृत्तं द्वादशारं तथैव च भूवृत्तरे संयुक्तं सूर्ययन्त्रं विधीयते श्रीं मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षं सूर्या आत्मा जगातस्थस्थुषश्च सूर्यो देवेमष संरोचामानां मर्योनयोषामभ्येति पश्चात् यत्रानरो देवयन्तो युगानि वितन्वते प्रतिभद्राय भद्रं भद्राश्वा हरितः सूर्यस्य चित्रा एतग्वा अनुमाद्या सह नमस्यन्तो दिव आपृष्ठमस्थुः परिद्या वा पृथिवी यन्ति सद्यः तत्सूर्यस्य देवत्वं तन्माहि मध्यागर्तोर्वितातं संजाभारा यदेदयुक्त हरितः सधस्थादाद्रात्रि वासस्तनुते स्मस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं गृणीते द्योर्पस्थे अनन्तमन्यदृशादस्य वाजः कृष्णमन्यद्धरितः सम्भारन्ति अद्यादे एवाउदिता सूर्यस्य नरंहासः पिप्रदानरावद्यात् तन्नो मित्रो वरुणो मामहन्तामदीति सिन्धुः पृथिवी उतद्यौः ओं नमो नारायणाय ओं श्रीं सूर्यार्त्यों भास्कराय नमः गीतकाराय नमः प्रगदयातरिहर ब्रह्मापुरमध्यमे संज्ञात् नमः साष्टांगस्कारं समर्पयामि ओं पर्जन्याय प्रगायता दिवस्पुत्राय मेढुषे स नो यवसमिच्छतु इदं वचः पर्जन्याय स्वराजे हृदो अस्त्वन्तरं तद्युयोता मयो भूर्वातो विश्वकृष्टयः सन्तवस्मे सुपिप्पला ओषधीर्देवगोपाः योगर्भमोषधीनां गवाङ्कृणोत्यर्वतां पर्जन्यः पुरुषीणां ओं नमो नारायणाय ओं श्रीं सूर्यादित्यों भास्कराय नमः द्युतिकराय धीमहि तन्नाट्य प्रचोदयात् हरिहर ब्रह्माण्डं उत्पन्नं विज्ञानच्छायोषधमेन सवितृ सूर्यनारायण परब्रह्मणे नमः नमस्कारं समर्पयामि ओं भूर्भुवस्वाहा ओं पुनर्मामयेत्विन्द्रियं पुनरायुः पुनर्भगः पुनर्ब्राह्मणमयितुमा
पुनर्द्रविणमयितुमा यन्मेद्यरेतः पृथिवीमस्कान् यदोषधीरप्यसरद्यदापः यदं तत्पुनरादते दीर्घायत्वाय वर्चसे यन्मेरेतः प्रसित्स्यते यन्म आजायते पुनः तेन माममृतं कुरु तेन सुप्रजसं कुरु ओं नमो नारायणाय ओं श्रीं सूर्यार्च्यं भास्करार्च्यं हद्युतग्रादिमहे समर्पयामि धरमेतद्व्रतं चरेत् त्वौवामासौ नियमः समासेन तस्मिन्नियमविशेषाः त्रिशवनमुदकोपस्पर्शी चतुर्थकालपाणभक्तः स्यात् अहरहर्वा भयेक्षमश्नीयात् औदुम्बरेभिः समिद्भिरग्निं परिचरेत् पुनर्मामयेत्विन्द्रियमित्येतेनानुवाकेन उद्धृतपरिपूताभिरद्भिः कार्यं कुर्वेत असञ्चयवान् अग्नये वायवे सूर्याय ब्रह्मणे प्रजापतये चंद्रमसे नक्षत्रेभ्यः ऋतुभ्यः संवत्सराय वरुणायारुणायेति व्रतहोमाः प्रवर्ग्यपदादेशः अरुणाकाण्डर्षयः अरण्ये धेयेरन् भद्रं कर्णेभिर्तिद्वेज पित्वा महानाम्नेभिर्दकुंसग्स्पर्श तमाचार्यो दद्यात् शिवाणस्यन्तमेत्योषधीरालभते सुमृडीकेति भूमिम् एवमपवर्गे धेनुर्दक्षिणा खगुं संवासश्चक्षौमम् अन्यद्वा शुक्लं यथा शक्ति वा एवग्स्वाध्याय धर्मेण अरण्ये ध्येयेत तपस्वी पुण्यो भवति तपस्वी पुण्यो भवति। ओं नमो नारायणाय ओं श्रीं सूर्यार्च्यं भास्करार्च्यं हद्युतग्रादिमहे तन्नो आदित्यः प्रचोदयात् ब्रह्मणे नमः साष्टांग नमस्कारं समर्पयामि। चिन्ताशोकप्रशमनमायुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व वस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष चेदश्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तभिः एष ब्रह्मा च विष्णु राज्यमादत्ते यो राजा सम्राज्यो वा सोमेन हेजते देवसुवामेतानि हवीगुंसि भवन्ति एतावन्तो वै देवानागं सभाः तयेवास्मै सभां प्रयच्छन्ति तयेनं पुनस्वदन्ते राज्याय देवसूराजा भवति पर्यात्या अनन्तरायाय सर्वस्वमोदिरात्रवर्तमहर्भवति सर्वस्याद्ये सर्वस्य जित्ये सर्वमेव तेनाप्नोति सर्वं जगति देवदेवस्यानन्दभोगोऽस्तु छत्रमाच्छादयामि चामरेण बीजयामि किन्दर्शयामि चितमश्रावयामि आन्धोलिकाहारोहयामि अश्वानारोहयामि रथानारोहयामि गजानारोहयामि समस्तराजोपचार भक्तिपचार शिक्ष्योपचार पूजा समर्पयामि एभिर्मया कृतैः त्रिजभास्करोक्तविधानेन पेतं भास्करं पद्महस्तं सकलभुवननेत्रं नोत्रनत्रोपदेयं तिमिरिगिरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्द्यं सुन्दरं विश्वरूपं नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रियेमयाय त्रिगुणात्मधारिणे विरिञ्चि नारायणशङ्करात्मने ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैष्टसमागम्य द्रष्टुमभ्यागतोरणम् उपागम्याब्रवीद्राममगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणुभ्यं सनातनं येन सर्वानरेन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपेन्नित्यमक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनमायुर्वर्धनमुत्तमं रश्मिमन्तं समुस्त्यन्तं देवासुरनमस्कृतं पूजयस्व वस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मकोऽप्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमोऽप्यपाम्पतिः पितरोपसवः स्वाध्याह्यश्विनो मरुतो मनुः वायुर्वन्यः प्रजाप्राणृतकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्
सुवर्णसदृशो भानुर्हिरण्यरेतादिवाकरः हरिदश्वसहस्रार्च्यः सप्तसप्तिर्मरीचिमान् तिमिरो नर्मधनशम्भुस्त्वष्टा मार्ताण्डांशुमान् हिरण्यगर्भस्य शिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनादस्तमो भेदीरुग्यजः सामपारगः घनवृष्टिर्वां मित्रो विन्ध्यवीधि प्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गलः सर्वतापदः महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाग्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमो उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्याय आदित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तपोघ्नाय हिमघ्नाय शत्रुघ्नाय अमितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामेकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय अर्चये लोकसाक्षणे नाशयत्यैव वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूणां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणतं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रेको राघव प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वादनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्धं समुपागमतो सर्वयत्तेन महतावधेस्तस्य धृतो भवतो अथर्वरवदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहर्ष्यमाणः निशचरपत्ति संशयं विदित्वा सुरगणमध्ये गतो वचस्त्वरेति।